श्रीनारायण कवचम्। राजोवाच गया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियम्। भगवंस्तन्ममाख्याहि वर्म नारायणात्मकम् यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुकुवाच व्रतः पुरोहितस्त्वाष्ट्रो महीन्द्रायानुप्रच्छते नारायणाख्यं वर्माः तदिहैकमनाश्रु। विश्वरूपवाच धौताङ्घ्रिपाणिराचम्य स पवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाक्यतः शुचिः। नारायणमयं वर्म सन्नह्येद भय आगते पादयोर्जानुनोरुर्वो उदरे हृद्यथोरसि। मुखे शिरस्यानुपूर्व्यादोङ्कारहीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययम् अथापि वा। करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तम् अङ्गुल्यङ्गुष्ठपर्वसु। न्यसेद्हृदय ओङ्कारं विकारमनुमूर्धनि शकारं तु भ्रुवोर्मध्ये प्रकारं शिखया दिशे। वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषु मकारं वस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेत् पुरः। सविसर्गं पठन्तं तत्सर्वदिक्षु विनिर्दिशेत् ॐ विष्णवे नमः इति। आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतम् विद्यातीतस्तपोमूर्तिम् इमं मन्त्रम् उदाहरेत्। ॐ हरिः विदद्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः कतगेन्द्रपृष्ठे। दरारिचर्मासि गतेषु चापपाशान् दधानोष्टपुरोष्टबाहुः। जलेषु मां प्रक्षतमत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात्। स्थलेषु मायावटुवामनोऽव्यात्रिविक्रमः केवतु विश्वरूपः। दुर्गेष्वटव्याजुमुखादिषु प्रभुः पायान्नसिंहो सुरयूथपाप्तिः। विमुञ्चतो यस्य महट्टहासम् दिशो विनेदुर्न्यपतंश्च गर्भा। रक्षत्वसौमात्मनि यज्ञकल्पः स्वदंश्रयोमीत धरोपराः। रामोद्रिकूटेष्वथ विप्रवासे सलक्ष्मणव्याद् भरताग्रजोऽस्मान्। मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात्। दत्तस्मयोगादथ योगनाथः पायात् गुणेशः कपिलः कर्मबन्धात्। सनत्कुमारोऽवतु कामदेवात् हयशीर्षा मां पथि देवहेलनाम्। देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यातशेषात्। धन्वन्तरिर्भक्त्वान् पात्वपथ्यात् द्वन्द्वाद्भयात् वृषभो निर्जितात्मा। यज्ञस्य लोकादवताञ्जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः। द्वैपायनो भगवानप्रबोधात् बुद्धस्तु पाखण्ड गणात् प्रमादात्। कल्किः कले कालमलात्रपातु धर्मावनायो रुक्तावतारः। मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गवमतवेणुः। नारायणः प्राण्व उदात्तशक्तिर्मध्यं दिने विष्णुररीन्द्रपाणि। देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो माम्। दोषे ऋषिकेश उतार्धरात्रे निशीथ एको वतु पद्मनाभः। श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसि धरो जनार्दनः।
दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्तात् भगवत्प्रयुक्तम् दन्दग्धि दन्दग्ध्यरिसैन्यमाशु कक्षं यथा वातसखो हुताशः गदेशनिस्पर्शन विस्फुलिङ्गे निष्पिन्द्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रः चूर्णयच्चूर्णयारी त्वं यातुधानः प्रमथः प्रेतमात्रपिशाच विप्रग्रह घोरदृष्टि दरेन्द्रविद्रावय कृष्णपूरितौ भीमस्वनोनेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्यम् ईशप्रयुक्तो मम छिन्दि छिन्दे चक्षुंषि चर्मं क्षतच्छन्द्रच्छादय विषामगो नाम हरपापचक्षुषाम् यन्नो भयं ग्रहेभ्यो भूत हेतुभ्यो द्रव्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्यो भव्य एव वा सर्वाण्येतानि भगवन् नामरूपास्त्रकीर्तनात् प्रयान्तु सक्षयं सद्यो येन श्रेयः प्रदीपगाः गरुडो भगवान् स्त्रोतस्तोभश्छन्दो मयः प्रभुः नक्षत्वशेष कृष्णेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषण यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवा यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या दत्ते शक्ति स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमधः समन्ताद् अन्तः बहिर्भगवान् नारसिंह प्रहापयल्लोकभयं स्वनेन स्वतेजसाग्रस्त समस्ततेजाः मगमन्निदमाख्यातं वर्म नारायणात्मकं विजेष्यस्यञ्जसा येन दंशितोऽसुरयूथपाम् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा वदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजतस्युग्रहादिभ्यो व्याध्यादिभ्यश्च गर्हिचेत् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौस मरुधन्वनी तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्तरथस्त्रीभिः व्रतो यत्र द्विजक्षयः गगनान्यपतत् सद्यः सव्यमानो ह्यवाक्षिराः सबालखिल्यवचनात् अस्तीन्यादाय विस्मतः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम सुमन्वगात् श्रीशुकुवाच य इदं शृणुयात् काले यो धारयति चात्रतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्याम् अधिगतो विश्वरूपा शतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे असुरान् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नारायणवर्मकथनं नामाष्टमोऽध्यायः।
सम्पूर्णम्।